फालचंद्राय नमः गजाननाय नमः वक्रतुंडाय नमः शूर्पकर्णाय नमः हेरंबाय नमः स्कंदपूरजाय नमः हरिद्रा महागणपतये नमः नानाविध परिमलपत्र पुष्पार्चनां समर्पयामि धूमाग्राभयामि दशांगं गुंगुलो धूपं सुगंधं समनोहरम् आघ्रेयं सर्वदेवानां धूपोऽयं प्रतिगृह्यता महागणपतये स्वाहा सुगंधधूपः साध्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया मंगलं दीपं त्रैलोक्यतिमिरापहम् महागणपतये स्वाहा ज्ञानप्रदोऽयं दीपः भूर्भुवः स्वाहास्त्रकवचाभ्यां स्वाहा कदलीफलद्वयं ताम्बूलं च निवेदयामि नैवेद्यानन्तरमाचमनीयं समर्पयामि ॐ आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभा प्राणकान्ताय श्रीगणेशाय मङ्गलम् श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने वल्लभा प्राणकान्ताय द्वात्रिंशत्कोटियुक्ताय श्रीगणेशाय मङ्गलं महागणपतये नमः नीराजनं दर्शयामि मादर पेरै कण्ணியானை மலையான் மகளோடு பாடி மாதர் பேரை கண்ணியானை மலையான் மகளோடு பாடி போதோடு நீர் சுமந்தேத்தி புகுவாரவர் பின் புகுவேன் யாதும் சுவடு படாமல் ஐயாறு அடைகின்ற போது காதல் மட பிடியோடும் களிறு வருவன கண்டேன் கண்டேன் அவர் திருப்பாதம் கண்டறியாதன கண்டேன் கண்டேன் அவர் திருப்பாதம் கண்டறியாதன கண்டேன் கண்டேன் அவர் திருப்பாதம் கண்டறியாதன கண்டே திருச்சிற்றம்பலம் प्रार्थनां समर्पयामि पुनः क्षदानि गृहीत्वा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये प्राणानां संहितया प्राणानायम्यां संहृतचैतन्यं स्फुरत्तारकाकारं जीवं हुंकारमूर्धनि विन्यस्य बीजविग्रहं हुंकारशिखान्तस्थं पर्यटकावच्छिन्नं सूक्ष्मं बिन्दुभूतम् एकाकिनं निरामयं कुंभकं कृत्वा संहारमुद्रयादाय कारणत्यागक्रमेण एकेनोद्घातेन ॐ हां हां हूं आत्मने नमः इति भोगिकर्मापभोगार्थं स्वादशान्तेष्वे संयोजयेत् एवं बीजवृत्त्या सूक्ष्मदेहशुद्धये आदिलोम्येन स्वेषस्वेषकारणेषु बिन्दुपर्यन्तं लयन्नयेत् गन्धे पृथ्वी जलं रूपे अग्निः स्पर्शे वायुः शब्दे व्योम
तन्मात्राः कामदाहङ्कारे वाक्पाणिपादपायुपस्थाख्यानि राजदाहङ्कारे श्रोत्र त्वक्चक्षुर्जिह्वाघ्राणाख्यानि मश्च सात्व्याहङ्कारे स च बुद्धौ सागुणेषु गुणतत्त्वं प्रकृतौ सारागविद्ये जगलायां पुंस्तत्त्वं कालोनियतिः कला च मायायाम् एवं विलीनानिति विभाव्य शुद्धविद्यातत्त्वम् ईश्वरतत्त्वे तत्सदाशिवतत्त्वे शक्तितत्त्वे तच्छिवतत्त्वे तदपि अक्षुब्धरूपे बिन्दो विलीनानिति विभावयेत् ततः स्थूलदेहं विशोधयेत् ॐ ह्लां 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 निवृत्तिकलायाः उम्फन् इति पृथिवीतत्त्वं शोधयित्वा ॐ ह्रीं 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 प्रतिष्ठाकलायाः उम्फट् इति अप्तत्वं शोधयित्वा ॐ ह्रूं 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 विद्याकलायाः फट् इति तेजस्तत्त्वं शोधयित्वा ॐ ह्यैं ह्यैं शान्तिकलायाः फट् इति वायुतत्त्वं शोधयित्वा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वदिनं मे मानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वदिनं मे मानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वदिनं मे मानये स्वाहा ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन हवितार्थेन देवो याति हूणा विपश्यन् स्वाहा अग्निन्दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं स्वाहा येषामिहे वशुपतिः पशूनां चतुष्पदामुदचद्विपदां निष्क्रीतो यै यज्ञियं भागमेतुरायस्पोषाय यजमानस्य सन्तु स्वाहा अश्वध्वजाय विद्महे पद्महस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा अश्वध्वजाय विद्महे पद्महस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा अश्वध्वजाय विद्महे पद्महस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा अश्वध्वजाय विद्महे पद्महस्ताय धीमहि सबुद्ध्यागमास्य विट्ठा सतश्च योऽनुहतश्च विव स्वाहा सप्तते अग्ने समिधः सप्तजिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा इदन्ति सप्तयोनिरापणस्वाघृतेन ॐ पूर्णाहुतिरुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः यामेव प्रतिष्ठति ॐ ग्ला श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजन्मेव समानाय वौषट् ॐ सां सौं शनसः सुब्रह्मण्याय वौषट् आदित्यादि नवग्रह देवताभ्यो वौषट् सूर्यनारायणाय वौषट् इति हुत्वा उपविशेत् भूरादिभिर्हुत्वा ॐ भूस्वाहा ॐ भुवस्वाहा ॐ सुवस्वाहा भूर्भुवस्वस्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशमाभ्यां स्वाहा अग्नये सुष्टकृते स्वाहा आयुर्हेतिं प्रदां ददुः ॐ न तत्र सूर्यो भाति न तत्र तारकं नेमा विद्युतो भान्ति कुतो यमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति सर्वस्याप्ति सर्वस्य सर्वमेव तेनाप्नोति सर्वं जयति महागणपतये नमः सूर्यनारायणाय नमः नीराजनं दर्शयामि
सर्वकृत्वात्मने करदलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः अर्हपूर्णमासात्मने हरहे स्वाहा चातुर्मास्यात्मने हिखायी भटे प्रोढभवन्धात्मने कवचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वोहटे सर्वकृत्वात्मने अत्राय भटे भोद्भवस्वरो मिदिग्बन्धः ध्यानम् आपातालनभत्तलान्तभवनब्रह्माण्डमाविस्फुरते ज्योतिष्पाटिकलिङ्गमौलिविलहत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीह मणिहं रुद्रानुवाकाञ्चपन्ने ध्याये दीक्षितहृदया ध्रुवदं विप्राभिञ्जेच्छिवं ब्रह्माण्डव्याप्तदेहा भजितहिमर्चा भालमाना भुजङ्गैः कण्ठे कालाः कवर्ताः कृतिकलाश्चण्डको दण्डहस्ताः त्रिक्षा रुद्राक्षमाला प्रकृतिविभवाः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रहोक्तप्रकटिविभवा नः प्रयच्छन्दहोख्यम् ॐ हञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनहश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यहश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे दुःखञ्च मे हयनञ्च मे शोषाच मे द्विदिनञ्च मे ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उतोत इह वे नमः नमस्ते अस्तु धन्वने बाहुभ्यां नमः यात इह शिवतमा शिवं बभूवते धनुः शिवाहरव्यायातवदयानो रुद्रमडय याते रुद्रशिवातनो रघोरापापकाहिनी यानस्तनवाहन्दमया गरिहं दाभुजागहेः यामिहं गरिहं दहस्ते बिभरिहस्तवे शिवाङ्गिरत्रदाङ्गुरमाहिगं तेः पुरहं जगते शिवेन वजहात्तागरिहाच्छा वदामसि यथानः सर्वमिज्जगदयक्मगं समनासते अद्धवोचतिवक्ता प्रथमो देव्याभयके हे गच्छ हर्वाञ्जम्भयन् सर्वा आचयातु धान्यः अशो व्यस्ताम्र अर्णौ तव भ्रतमङ्गलः ये चे मागं रुद्राभिदो दिक्षदातः रहो वैहागं हेड एमहे सव्यावहर्पदि नीलग्रीवो विलोहितः तैनं गोपा अदृहन्नदृहन्नुदहार्यः तैनं विद्वा भूतानहदट्टमडयादिनः मा अस्तु नीलग्रीवाय राक्षाय मेढये अथो ये अस्य हत्वा नाहन्देभ्यकरन्नमः नमञ्च धन्वनस्तमभयो राम्नियोर्जाम् या यदेह तैह वः परादा भगवो वव अवदत्यधनुत्तगं रहत्राकहते हृदे हेरिहल्यानां खाय्वानस्तु मना भव विद्यन्धनुः कवर्दिनो विहल्यो बाणवागम् उत स्नेहन्नत्येह व आभुरस्य निहङ्गतिः याते हेतर्मेढुट्टमहते बभूवदे धनुः तयात्मान् विश्वदस्तमयक्मया परिभुज मते अस्तायुधायानाददाय धिष्णवे भाभ्यामतदे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरत्मान्मनक्कविपदः अथो यहितस्तवारे आत्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय हर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्येषाञ्जपतये नमो नमो वृक्षेभ्यो हरिगेहेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय प्रिहेमदेवतीनां पतये नमो नमो बभ्याय विव्याधिनेन्नानां पतये नमो नमो हरिगेहायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेति जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः सूताय हन्द्याय वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय कृन्दय देवतीनां पतये नमो नमः कृष्णवीताय धावते अत्तनां पतये नमः
नमः सहमानाय व्याधिना व्याधिनीनां पदये नमो नमः कगभाय शङ्गिने एनानां पदये नमो नमो निशङ्गिनयुषुभिमते तस्कराणां पदये नमो नमो वञ्चदे परिवञ्चदे स्थायोनां पदये नमो नमो निचेरवे परिजरायारण्यानां पदये नमो नमः श्रीकाविभ्यो जगागुंसभ्यो मष्णदां पदये नमो नमो सिमभ्यो नक्कञ्जलभ्यः प्रगृन्दानां पदये नमो नमो स्नेहिने गिरिजराय कुलञ्चानां पदये नमो नमः मध्यो धन्वाविभ्यश्च वो नमो नमः धन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छभ्यो षजभ्यश्च वो नमो नमोऽस्यभ्यो विद्येभ्यश्च वो नमो नमः आदीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाभ्याक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेना सेनानिभ्यश्च वो नमो नमः खड्गभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः कक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो दण्डकृभ्यश्च वो नमो नमो मृगयेभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च निगन्धाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च पिविष्टाय च नमो मेदुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरहे नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्रण्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च अवबिन्दते च नमो वर्मिने च वरुथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निशङ्किने च श्रुतिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च धन्वने च नमः स्मृत्याय च पथ्याय च नमः कात्याय च नीप्याय च नमः सूद्याय च हरस्याय च नमो नाद्याय च वैखण्डाय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्याय च रेप्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय योरे वधाय च नमो अम्द्रे च हनीकसे च नमो वृक्षेभ्यो हरिकेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवदराय च नमः तीर्थ्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रवथ्याय च नमः क्षयंशिलाय च क्षयनाय च नमः कपर्दिने च बलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेष्ट्याय च नमः काट्याय च परेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागन्तव्याय च रजस्याय च नमः शिष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च हौर्ण्याय च नमः पर्ण्याय च वर्णहत्याय च नमो बगुरमाणाय च विघ्नते च नमः प्रक्षिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमो आमीवत्केभ्यः
द्रापे अन्धसस्पदे दरिद्रनीललोहित येषाम् पुरुषाणाम् येषाम् पशूनाम् रोमो येषाम् किञ्चनामवदे याते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृतजीवसे इमागुं रुद्राय तवसे कवर्दिने क्षयद्वीराय प्रभरामहे वदिम् यथा नश्यमः द्विपदे चतुष्पदे विश्वं वर्षङ्ग्रामे अस्मिन् मृडादुरम् मृडानो रुद्रोदनो क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मनुराय जय पिता रुद्र प्रणीतो मानो महान्तमुतमानोर्भकं मानवक्षन्दमुतमानवक्षितम् मानोवधे पितरं मोतमातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोके तनये मान आयुष्मानो गोष्मान् अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितो वधीरविष्मन्तो नमसा विधेमते आरात्ते गोघ्नवतवोर्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नोऽधिचदेव ब्रूह्यदा शर्म यच्छद्विवर्हा स्तु हि श्रुतं गत्प्रसदयुवानं मृगण्डभेमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणकृपरित्वेषस्य धर्मनिरखायोः अवस्थिरा भगवद्भ्यस्तनश्वमेध्वस्तोकाय तनयाय मृडय मीढमहिवानस्मनाभ परमे विप्राय तन्निधाय कर्यं वदानहारविनागमि प्रदाविहे विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयान्यमस्मन्निव वन्दताः सहस्राणि सहस्रधा बाहवोस्तव हेतयः तासामीजानो भगवः पराजीनामुखाकृभिः सहस्राणि सहस्रशो ये रुद्राणि भूम्याम् तेषां सहस्रयो दिने वधन्वानि तन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाहि नीलग्रीवाश्रिकण्ठाः शर्वादक्षमाजराः नीलग्रीवाश्रिकण्ठादिवकं रुद्रापश्रिताः ये वृक्षे स्वस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासः कवर्दिनः ये अन्येषु विद्यन्ति पात्रेषु पदो जनाने ये वधामतिरक्षयाय वृदाय विदः ये तीर्थानि प्रचरन्ति शृगावन्तो निशङ्गिनः ये तावन्तश्च भूयागिंसश्च दिशो रुद्राविदस्थिरे ते यागिंसहस्रयो दिने वधन्वानि तन्महे नमो रुद्रेभ्यो ये पृथिव्याय ये अन्तरिक्षे ये दिव्ये ह्यामन्नं वारो वर्षमशवस्तेभ्यो दिश प्राचीर्दश दक्षिणादश प्रतीचीर्दशो वीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृदयन्त देयं विस्माच्चनादेदं भोजं भेदधामि त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् यो रुद्रार्णव्याप्स्य वोरधीश यो रुद्रो विश्वाभुवनावेदस्मै रुद्राय नमोऽस्तु तमोष्टुभयस्वसस्मृहन्वायो विश्वस्य क्षयदिभेहजस्य यक्ष्वामहे वो मनसाय रुद्रन्नमोभिर्देव वसुरन्धवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेहजोयकं शिवाभीमर्षणः ये ते सहस्रमयुतं पाशामृत्योमर्त्याय हन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मायशान्तकः तेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः पञ्चदमे सप्तदमे नवदमे एकादशदमे त्रयोदशदमे पञ्चदशदमे सप्तदशदमे नवदशदमे एकविंशतिष्ठमे त्रयोविंशतिष्ठमे पञ्चविंशतिष्ठमे सप्तविंशतिष्ठमे नवविंशतिष्ठमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतस्रश्चमे षोडशमे द्वादशतमे षोडशतमे विंशतिष्ठमे चतुर्विंशतिष्ठमे षड्विंशतिष्ठमे द्वात्रिंशत्तमे चतुर्विंशत्तमे चत्वारिंशत्तमे
सप्तमेतदश्चत्वारिकं सत्यमेताचत्वारिकं सत्यमेवादश्च प्रथमश्च सवश्च मूर्धाच विष्णुश्चान्द्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडादे बहोर्मनर्यज्ञने बृहस्पतिरुक्तामदानिदगं तिरद्विश्वे देवासोक्तवाच प्रतिविमा धर्मामाहिकं सेर्मधुमनिश्चय मधुवक्ष्यामि मधुमदेष्यामि मधुमदेन्द्रेभ्यो वाचमध्यादकं रोषेण्यामनश्चेभ्यस्तं वा देवा वन्तु सभायै पितराणि वदन्तु ॐ शान्ति शान्ति शान्तिः पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यदष्टादशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यत्तभव्यम् उदामृतत्वस्य जानः यदन्नेनाधिरोहति एतावानस्य महिमा अतो जायाति स पौरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्धो वै पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामते शासनानशने अभि तस्मात् विराजजायत विराजोऽधिपौरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमुखो पुरः यत्पुरुषेण हविषाः देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मशरद्भविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यप्यन्तन्वानाः अभग्नं पुरुषं पशुं तयज्ञं वर्षे प्रोक्षन् पुरुषं जातमकृतः तेन देवा यजन्त साध्यार्षयस्तये तस्मात् सर्वहुतः हम्भदं बृहदाद्यम् अशगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्रये तस्मात् सर्वहुतः रचः सामान्यजिरे छन्दागुंसजग्निरे तस्मात् रजस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावो जग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं जगदुः कतिधा व्यकल्पयन् मुखङ्गिमस्य गौबाहो काभूरो वादाउच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः पूरोदरस्य द्वैष्यः पद्भ्यां सौद्रो अजायत चन्द्रमा मनसो जातः चक्षुर्सौर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासेदन्तरिक्षं शेषोऽद्यो समर्तत पद्भ्यां भूम्यर्दिहश्रोत्रात् तथा लोकायुमकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमहस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनयदास्ते दाता पुरस्तायमुदाजहार सक्रः प्रविद्वान् प्रतिहस्तदस्रः तदेवं श्रीत्वामृतैः भवति नान्यपन्थावयनाय विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाहं महिमानः सदन्ते यत्र पूर्वे साध्या सन्ति देवाः अश्विनोर्वैषज्येन वेददय ब्रह्मवर्तदायाभिन्दामे देवस्य स्वादहितुप्रथमे अश्विनोर्बाहुभ्यां कोट्नास्ताभ्यां सरस्वत्यै भैरज्येन वीर्यायान्नाद्यायाभिन्दामे देवस्य स्वादवितुप्रथमे अश्विनोर्बाहुभ्यां कोट्नास्ताभ्याम् इन्द्रस्येन्द्रियेण बलायाभिन्दामे देवस्य स्वादवितुप्रथमे अश्विनोर्बाहुभ्यां कोट्नास्ताभ्यां सरस्वत्यै वाचयन्तर्यन्त्रेणाग्ने साम्राज्येनाभिरुञ्जामीन्द्रचर्वासाम्राज्येनाभिरुञ्जामि बृहस्पते स्वासाम्राज्येनाभिरुञ्जामि आयराजाते सुप्रजास्तमाजाते सदा
यादवनस्यामाजात् उत्तरां देवयज्ञामाजात् भोयावेत्करणमाजात् दिव्यन्धामाजात् विश्वम्रियमाजात् यदनेन विनाशात् तदस्यात् तदस्मै देवाराधन्ता द्रपदादिवेन्मत्राणः सन्नग्नाद्वेमलादिव होदं पवित्रेणेवाज्यम् आपश्यन्धं तमैनदः पवित्रः पवित्रो वा सर्वावताङ्गदापि वा यस्मरेत्साम्बमीदानं तवाज्ञाभ्यन्तरस्तुतिः मुकीबलहमायुक्तं नागवल्लीलेतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् समस्तपरिवारदेवताभ्यः स्वाहा आलिकीर्कण्डानि ताम्बूलं च निवेदयामि समर्पयामि सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति समस्तपरिवारदेवताभ्यो नमः हप्तमकर्पूरनीराजनदीपं दर्शयामि ॐ गजाननं चन्द्रसमानवर्णं सदन्तपाशाङ्कुशलड्डकं च हस्तैर्दधानं कमलासनस्थं विघ्नेश्वरं नौमि सदा प्रसन्नम् ॐ ग्लां ग्लौं गं गणपत्यासनाय नमः ग्लां ग्लौं गं गणपतिमूर्तये नमः ॐ गामृतयाय नमः ॐ गीं शरसे नमः ॐ गं शिखाय नमः गैं कवचाय नमः गौ नेत्रेभ्यो नमः ॐ सहस्राय नमः ग्लां ग्लौं गं गणपतये नमः ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ दैमाधुराय नमः ॐ सुमुखाय नमः ॐ प्रमुखाय नमः ॐ सन्मुखाय नमः ॐ कृतिने नमः ॐ ज्ञानदीपाय नमः ॐ सुगणितये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिभिते नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महन्मान्याय नमः ॐ मृडात्मजाय नमः ॐ पुराणाय नमः ॐ पुरुषाय नमः ॐ पूष्णे नमः ॐ पुष्करिणे नमः ॐ पुण्यकृते नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकृते नमः ॐ चामीकरप्रभाय नमः ॐ सर्वस्मै नमः ॐ सर्वभाष्याय नमः ॐ सर्वकर्त्रे नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धाय नमः ॐ सर्ववन्द्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजटाराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलदाय नमः ॐ ब्रह्मदार्ध्याय नमः ॐ प्राज्ञाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ धृतिमते नमः ॐ मतिमते नमः
ओम कामिने नमः ओम कवित्तप्रियाय नमः ओम ब्रह्मचारिणे नमः ओम ब्रह्मरूपिणे नमः ओम ब्रह्मविते नमः ओम ब्रह्मवन्द्याय नमः ओम जिष्णवे नमः ओम विष्णुप्रियाय नमः ओम भक्तजीविताय नमः ओम जितमन्मदाय नमः ओम ऐश्वर्यदाय नमः ओम गृहस्थ्याय नमः ओम सिद्धसेविताय नमः ओम विघ्नकर्त्रे नमः ओम विघ्नहन्त्रे नमः ओम विश्वनेत्रे नमः ओम विराजय नमः ओम स्वराजय नमः ओम श्रीपतये नमः ओम वाक्पतये नमः ओम श्रीमते नमः ओम शृंगकारिणे नमः ओम श्रुतवत्सलाय नमः ओम शिवप्रियाय नमः ओम शीघ्रकारिणे नमः ओम शाश्वताय नमः ओम शिवनन्दनाय नमः ओम बलोत्तराय नमः ओम भक्तनिधये नमः ओम भावगम्याय नमः ओम भवात्मजाय नमः ओम महते नमः ओम मंगलदायिने नमः ओम महेशाय नमः ओम महिताय नमः ओम सत्यधर्मिणे नमः ओम सताधाराय नमः ओम सत्याय नमः ओम सत्यपराक्रमाय नमः ओम शुभांगाय नमः ओम शुभ्रदन्ताय नमः ओम शुभदाय नमः ओम शुभविग्रहाय नमः ओम पंचपादगणाशिने नमः ओम पार्वतीप्रियनन्दनाय नमः ओम विश्ववेशाय नमः ओम विपाद्राध्यापदाय नमः ओम वीरवराग्रजाय नमः ओम कुमारगुरुवन्द्याय नमः ओम गुञ्जरासुरभञ्जनाय नमः ओम वल्लभाय नमः ओम वराभयकराम्बुजाय नमः ओम सुधाकलशहस्ताय नमः ओम सुधाकरकलाधराय नमः ओम पंचहस्ताय नमः ओम प्रदाशिने नमः ओम पुराधनाय नमः ओम वरसिद्धिविनायकाय नमः श्री महागणपतये नमः ओम सां सुब्रह्मण्याय नमः सूर्यनारायणस्वामिने नमः अष्टोत्तर शतनामावली अर्चनां समर्पयामि। ओम मातृभ्यो नमः सप्रतसभां मे गोपाय मेधाभ्यासभासतः तानिन्द्रियावदः कुरु मायुर्वाहतः अहे बुद्धियमन्त्रं मे गोपाय स्त्रीविदा विदुः सामान्यजोगंषी श्रीरमृता सता यो वैतां ब्रह्मणो वेद तेनावृताम्बुरीं ब्रह्म च ब्रह्मा च कीर्तिं प्रजां ददुः महागणपतिर्मा सुब्रह्मण्याय नमः सूर्यनारायणस्वामिने नमः अलङ्कारदीपं दर्शयामि। सोमो वा एतस्य राज्यमाधत्ते यो राजा सन्राज्यो वा सोमेन यजते देवसुवामेतानि हवीगंषि भवन्ति एतावन्तो वै देवानागुं सवाः तयेवास्मै सवान् प्रयच्छन्ति तयेनं पुनः सुवन्ते राज्याय देवशूराजा भवति। अतत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भाषा सर्वमिदं विभाति उत्तरनीराजनं दर्शयामि। हर नमः पार्वतीपतये हर हर महादेव। कन्नाडुडय शिवने पोट्री கற்பகவிநாயகம் பஜே வெற்றிவேல் முருகனுக்கு ஆதிகுருநாத சுவாமிக்கு
सूर्यनारायण भगवान की ओ